नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद मेल्पत्तूर् नारायणभट्टपादेन विरचितात् श्रीमन्नारायणीयात् दक्षचरितं वृत्तवधं प्रभृति त्रयोविंशतितम दशकात् समुद्धृतः चतुर्थः श्लोकः अहमत्र पठामि। प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरस प्रभावात् लब्ध्वैकपुत्रमथ तत्र हदे सपत्नी संघैः अमुह्यदवशस्तव माययासौ। अथ श्लोकस्य पदच्छेदः। प्राक् शूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिः अंगिरसः प्रभावात् लब्ध्वा एकपुत्रम् अथ तत्र हदे सपत्नी संघैः अमुह्य अवशः तव मायया असौ। अनन्तरम् अन्वयः। प्राक् शूरसेन विषये चित्रकेतुः नृपतिः किल अंगिरसः प्रभावात् पुत्राग्रही सन् अथ एकपुत्रं लब्ध्वा तत्र सपत्नीसङ्घैः हदे सदि असौ तव मायया अवशः अमुह्य। अन्ते श्लोकस्य सारांशश्च। पुरा शूरसेनदेशे राजा चित्रकेतुः पुत्रलाभार्थम् अभिलषन् हृषेः अंगीरसस्य अनुग्रहात् पुत्रप्राप्तिम् अभवत् च। जातपुत्रश्च राज्ञः सपत्नीभिः निहते सदि अत्यन्तं विषण्णः सः भवत्मायया मोहाल्सितः अभवत् इति श्लोकस्य सारांशः। धन्यवादः।